ઓમ અથ શ્રી ગણપતિ અથર્વ શીર્ષ આ સ્તોત્રથી શ્રીજી મહારાજનો અભિષેક થાય દૂધ અધ્વાજળથી અભિષેક કરી શકાય અને અથર્વ પાઠ થાય ત્યાં સુધી બાકીના સર્વે જણ ઓમ ગંગ ગણપતયે નો ધીમા અવાજે જાપ કરે તો અવશ્ય સુંદર ફળ મળે છે ઓ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवस्रोतारम् अवधातारं। अवधातारम् अवानुचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् पुरस्तात् अवोत्तरात्तात् अव दक्षिणात्तात् अव च ऊर्ध्वातात् अवा अधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वक् पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यां त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम् गणादिन् पूर्वमुच्चार्य वरणादिंस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दु लसितं तारेण रुद्धम् एतात् तव मनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च अन्त्यरूपं बिन्दुः उत्तररूपं नादः सन्धान सन्धिः शैषा गणेशविद्या गणकऋषिः निसृद्गायत्रिश्छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदया एकदन्तं चतुरहस्तं पाशमं कोशधारिणीम् रदं च वरदं हस्तेर् बिभ्राणं मुषकध्वजम् रक्तं लम्बोदरं सुर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्त्यानुकम्पिनं देवं जगत्काराणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः ॐ नमो व्रातपतये ॐ नमो गणपतये ॐ नमः प्रमथपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः ॐ गङ्गणपतये नमः